Welcome to learning the Bhagavad Gita, chapter 3, text number 29 through 43. Bhagavad Gita Dhyan Vandan. Om Partaya Pratibodhitam Bhagavata Narayane Swayam Vyasena Gratita Purana Munina Madhye Mahabharatam Advaitamrutavarshiniം Bhagavatiಂ Ashtadasadhyayini Mambatvam Anusandadami Bhagavad Gite Bhave Dvaishinam Sham Brahma Varunendra Rudra Maruta Stunvanti Divestave Vedai Sanghapada Ramopanishadai Gayantiyam Samaga Dhyanavastita Dadgatena Manasa Pashyantiyam Yogino Yashyantam Navidu Surasuragana Devayatas May Namaha. Chapter 3, text number 29. Praktir guna sammudaha sad praktir guna sammudaha praktir guna sammudaha praktir guna sammudaha sajjante guna karmasu sajjante guna karmasu sajjante guna karmasu Prakutir guna sammudaha sajjante guna karmasu Prakutir guna sammuda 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 sajjante guna karmasu Tan Krishna Vidomandan Tan Krishna Vidomandan Tan Krishna Vidomandan Tan Krishna Vidomandan Krishna Vinna Vichalayet Krishna Vinna Vichalayet Krishna Vinna Vichalayet Tan Krishna Vidomandan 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 Krishna Vinna Vichalayet Praktir guna sammuda sajjante guna karmasu Tan Krishna Vidomandan Krishna Vinna Vichalayet Praktir guna sammuda sajjante guna karmasu Tan Krishna Vidomandan Krishna Vinna Vichalayet Praktir guna sammuda sajjante guna karmasu Tan Krishna Vidomandan Krishna Vinna Vichalayet Prakute guna sammuddha sajjante guna karmasu Tan Krishna Vidomandan Krishna Vinna Vichalayet. Verse number 30.
मयि सर्वाणि कर्माणि, मयि सर्वाणि कर्माणि, मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, संन्यस्याध्यात्मचेतसा, संन्यस्याध्यात्मचेतसा। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, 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 मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा। निराशीर निर्ममो भूत्वा, निराशीर निर्ममो भूत्वा, निराशीर निर्ममो भूत्वा युध्यस्व विगतज्वरः, युध्यस्व विगतज्वरः, युध्यस्व विगतज्वरः, युध्यस्व विगतज्वरः। निराशीर निर्ममो भूत्वा युध्यस्व विगतज्वरः, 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 निराशीर निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, निराशीर निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, निराशीर निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, निराशीर निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि संन्यस्याध्यात्मचेतसा, निराशीर निर्ममो भूत्वा युध्यस्व विगतज्वरः। वर्स नंबर 31। एमे मतमिदं नित्यम्, एमे मतमिदं नित्यम्, एमे मतमिदं नित्यम्, एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः, अनुतिष्ठन्ति मानवाः, अनुतिष्ठन्ति मानवाः, अनुतिष्ठन्ति मानवाः। एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः, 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 एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः। श्रद्धावन्तो न सूयन्तो, श्रद्धावन्तो न सूयन्तो, श्रद्धावन्तो न सूयन्तो, श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः, मुच्यन्ते तेऽपि कर्मभिः, मुच्यन्ते तेऽपि कर्मभिः, मुच्यन्ते तेऽपि कर्मभिः। श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः,
श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः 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 ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः वर्ष नंबर 32 ये त्वे तदभ्यसूयन्तो ये त्वे तदभ्यसूयन्तो ये त्वे तदभ्यसूयन्तो ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् नानुतिष्ठन्ति मे मतम् ये त्वे तदभ्यसूयन्तो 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 नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढांस्तान् सर्वज्ञान विमूढांस्तान् सर्वज्ञान विमूढांस्तान् सर्वज्ञान विमूढांस्तान् विद्धि नष्टान् चेतसः विद्धि नष्टान् चेतसः विद्धि नष्टान् चेतसः विद्धि नष्टान् चेतसः सर्वज्ञान विमूढांस्तान् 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 विद्धि नष्टान् चेतसः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढांस्तान् विद्धि नष्टान् चेतसः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढांस्तान् विद्धि नष्टान् चेतसः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढांस्तान् विद्धि नष्टान् चेतसः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढांस्तान् विद्धि नष्टान् चेतसः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढांस्तान् विद्धि नष्टान् चेतसः वर्ष नंबर 33 सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः
सदृशं चेष्टते स्वस्याः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि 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 सदृशं चेष्टते स्वस्याः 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 प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति निग्रहः किं करिष्यति निग्रहः किं करिष्यति प्रकृतिं यान्ति भूतानि निग्रह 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 किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। Verse number 34. इंद्रियस्येन्द्रियस्यार्थे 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 रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ रागद्वेषौ व्यवस्थितौ इंद्रियस्येन्द्रियस्यार्थे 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 रागद्वेषौ व्यवस्थितौ तयोर्नवसमागच्छेत् तयोर्नवसमागच्छेत्
तयोर्नवसमागच्छेत् तयोर्नवसमागच्छेत् तौ हि तौ हीश्य तौ हि अस्य परिपन्थिनो तौ हि अस्य परिपन्थिनो तौ हस्य परिपन्थिनो तौ हस्य परिपन्थिनो तयोर्नवसमागच्छेत् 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 तौ हस्य परिपन्थिनो इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ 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 तयोर्नवसमागच्छेत् तौ हस्य परिपन्थिनो वर्स नंबर 35 श्रेयोंस धर्मो विगुणः श्रेयोंस धर्मो विगुणः श्रेयोंस धर्मो विगुणः श्रेयोंस धर्मो विगुणः परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् परधर्मात् स्वनुष्ठितात् श्रेयोन् स्वधर्मो विगुणः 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 परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः स्वधर्मे निधनं श्रेयः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः परधर्मो भयावहः परधर्मो भयावहः स्वधर्मे निधनं श्रेयः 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 परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः
परधर्मो भयावहः। वर्ष नंबर 36। अर्जुन उवाच अत केन प्रयुक्तोऽयम् अत केन प्रयुक्तोऽयम् अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः पापं चरति पूरुषः पापं चरति पूरुषः। अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः। अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः। अनिच्छन् अपि वाष्णेय अनिच्छन्नपि वाष्णेय अनिच्छन्नपि वाष्णेय अनिच्छन्नपि वाष्णेय बलादीव नियोजितः बलादीव नियोजितः बलादीव नियोजितः। अनिच्छन्नपि वाष्णेय बलादीव नियोजितः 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 अनिच्छन्नपि वाष्णेय बलादीव नियोजितः। अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादीव नियोजितः। अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादीव नियोजितः। अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादीव नियोजितः। अत केन प्रयुक्तोऽयम् पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादीव नियोजितः। वर्ष नंबर 37। श्री भगवान उवाच काम एष क्रोध एष काम एष क्रोध एष काम एष क्रोध एष काम एष क्रोध एष रजोगुण समुद्भवः रजोगुण समुद्भवः रजोगुण समुद्भवः। काम एष क्रोध एष रजोगुण समुद्भवः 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 काम एष क्रोध एष रजोगुण समुद्भवः। महासनो महापाप्मा महासनो महापाप्मा महासनो महापाप्मा महासनो महापाप्मा विद्येन मीह वैरिणम् विद्येन मीह वैरिणम् विद्येन मीह वैरिणम्
विद्येन मीह वैरिणम् महासनो महापाप्मा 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 विद्येन मीह वैरिणम् काम एष क्रोध एष रजोगुण समुद्भवः महासनो महापाप्मा विद्येन मीह वैरिणम् काम एष क्रोध एष रजोगुण समुद्भवः महासनो महापाप्मा विद्येन मीह वैरिणम् काम एष क्रोध एष रजोगुण समुद्भवः महासनो महापाप्मा विद्येन मीह वैरिणम् काम एष क्रोध एष रजोगुण समुद्भवः महासनो महापाप्मा विद्येन मीह वैरिणम् वर्स नंबर 38 धूमेना व्रियते वह्निर् धूमेना व्रियते वह्निर् धूमेना व्रियते वह्निर् धूमेना व्रियते वह्निर् यथादर्शो मलेन च यथादर्शो मलेन च यथादर्शो मलेन च यथादर्शो मलेन च धूमेना व्रियते वह्निर् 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 यथादर्शो मलेन च यतोल्बेना वृतो गर्भस् यतोल्बेना वृतो गर्भस् यतोल्बेना वृतो गर्भस् यतोल्बेना वृतो गर्भस् तथा तेनेदमावृतम् तथा तेनेदमावृतम् तथा तेनेदमावृतम् तथा तेनेदमावृतम् यतोल्बेना वृतो गर्भस् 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 तथा तेनेदमावृतम् धूमेना व्रियते वह्निर् यथादर्शो मलेन च यतोल्बेना वृतो गर्भस् तथा तेनेदमावृतम् धूमेना व्रियते वह्निर् यथादर्शो मलेन च यतोल्बेना वृतो गर्भस् तथा तेनेदमावृतम् धूमेना व्रियते वह्निर् यथादर्शो मलेन च यतोल्बेना वृतो गर्भस् तथा तेनेदमावृतम् धूमेना व्रियते वह्निर् यथादर्शो मलेन च यतोल्बेना वृतो गर्भस् तथा तेनेदमावृतम्
Verse number 39. Avritam jnanametena. Avritam jnanametena. Avritam jnanametena. Avritam jnanametena. Jnanino nityavaidina. Jnanino nityavaidina. Jnanino nityavaidina. Jnanino nityavaidina. Avritam jnanametena. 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 Jnanino nityavaidina. Kamarupen Kaunteya. Kamarupen Kaunteya. Kamarupen Kaunteya. Kamarupen Kaunteya. Duspurena nalena cha. Duspurena nalena cha. Duspurena nalena cha. Duspurena nalena cha. Kamarupena Kaunteya. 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 Duspurena nalena cha. Avritam metena. Avritam jnanametena. Jnanino nityavaidina. Kamarupena Kaunteya. Duspurena nalena cha. Avritam jnanametena. Jnanino nityavaidina. Kamarupena Kaunteya. Duspurena nalena cha. Avritam jnanametena. Jnanino nityavaidina. Kamarupena Kaunteya. Duspurena nalena cha. Avritam jnanametena. Jnanino nityavaidina. Kamarupena Kaunteya. Duspurena nalena cha. Verse number 40. Indriyani manobuddhir. Indriyani manobuddhir. Indriyani manobuddhir. Indriyani manobuddhir. Ashyadhisthana muchyate. Ashyadhisthana muchyate. Ashyadhisthana muchyate. Ashyadhisthana muchyate. Indriyani manobuddhir. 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 Ashyadhisthana muchyate. Eter vimohayatyesha. Eter vimohayatyesha. Eter vimohayatyesha. Eter vimohayatyesha. Jnanamavritya dehinam. Jnanamavritya dehinam. Jnanamavritya dehinam. Eter vimohayatyesha. Jnanamavritya dehinam. Eter vimohayatyesha. Jnanamavritya dehinam.
एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम् इंद्रियाणि मनोबुद्धिर अस्यादिष्टानमुच्यते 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 एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनम्। Verse number 41. तस्मात्त्वम् इंद्रियाण्यादौ तस्मात्त्वम् इंद्रियाण्यादौ तस्मात्त्वम् इंद्रियाण्यादौ तस्मात्त्वम् इंद्रियाण्यादौ नियम्य भरतर्षभ नियम्य भरतर्षभ नियम्य भरतर्षभ नियम्य भरतर्षभ तस्मात्त्वम् इंद्रियाण्यादौ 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 नियम्य भरतर्षभ पाप्मानं प्रजहीयेनम् पाप्मानं प्रजहीयेनम् पाप्मानं प्रजहीयेनम् पाप्मानं प्रजहीयेनम् ज्ञान विज्ञान नाशनम् ज्ञान विज्ञान नाशनम् ज्ञान विज्ञान नाशनम् ज्ञान विज्ञान नाशनम् पाप्मानं प्रजहीयेनम् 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 ज्ञान विज्ञान नाशनम् तस्मात्त्वम् इंद्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीयेनम् ज्ञान विज्ञान नाशनम् तस्मात्त्वम् इंद्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीयेनम् ज्ञान विज्ञान नाशनम् तस्मात्त्वम् इंद्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीयेनम् ज्ञान विज्ञान नाशनम् तस्मात्त्वम् इंद्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजहीयेनम् ज्ञान विज्ञान नाशनम्। Verse number 42. इंद्रियाणि परण्याहुर इंद्रियाणि परण्याहुर इंद्रियाणि परण्याहुर इंद्रियाणि परण्याहुर इंद्रियाणि परण्याहुर इंद्रियेभ्यः परं मनः इंद्रियेभ्यः परं मनः इंद्रियेभ्यः परं मनः
इंद्रियेभ्यः परं मनः इंद्रियाणि पराण्याहुर् इंद्रियेभ्यः परं मनः इंद्रियाणि परण्याहुर् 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 इंद्रियेभ्यः परं मनः मनस्सस्तु परा बुद्धिर् मनस्सस्तु परा बुद्धिर् मनस्सस्तु परा बुद्धिर् मनस्सस्तु परा बुद्धिर् यो बुद्धेः परतस्तु सः यो बुद्धेः परतस्तु सः यो बुद्धेः परतस्तु सः मनस्सस्तु परा बुद्धिर् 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 यो बुद्धे परतस्तु सः इंद्रियाणि परण्याहु इंद्रियेभ्यः परं मनः मनस्सस्तु परा बुद्धिर् यो बुद्धेः परतस्तु सः इंद्रियाणि परण्याहुर् इंद्रियेभ्यः परं मनः मनस्सस्तु परा बुद्धिर् यो बुद्धेः परतस्तु सः इंद्रियाणि परण्याहुर् इंद्रियेभ्यः परं मनः मनस्सस्तु परा बुद्धिर् यो बुद्धे परतस्तु सः इंद्रियाणि परण्याहुर् इंद्रियेभ्यः परं मनः मनस्सस्तु परा बुद्धिर् यो बुद्धेः परतस्तु सः वर्स नंबर 43 एवं बुद्धेः परं बुद्ध्वा एवं बुद्धेः परं बुद्ध्वा एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना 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 एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना एवं बुद्धेः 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 परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो जहि शत्रुं महाबाहो जहि शत्रुं महाबाहो कामरूपं दुरासदम् कामरूपं दुरासदम् कामरूपं दुरासदम् कामरूपं दुरासदम् जहि शत्रुं महाबाहो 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 कामरूपं दुरासदम्
एवं बुद्धे परम बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रु महाबाहो कामरूपम दुरासदम। एवं बुद्धया परम बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रु महाबाहो कामरूपम दुरासदम। एवं बुद्धया परम बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रु महाबाहो कामरूपम दुरासदम। एवं बुद्धया परम बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रु महाबाहो कामरूपम दुरासदम। ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। हरि ओम तत्सत्। हरि ओम तत्सत्। हरि ओम तत्सत्। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।